ओम श्री परमात्मने नमः। गीताभ्यास 15-5 निर्माणमोहाजितसंगदोषाः निर्माणमोहाजितसंगदोषाः पदच्छेदे निर्माणमोहाः जितसंगदोषाः अध्यात्मनित्या विनिवृत्तकामाः पदच्छेदे अध्यात्मनित्याः विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्पदच्छते द्वन्द्वैः विमुक्ताः सुखदुःखसंज्ञैः गच्छन्ति मूढाः पदमव्ययं तत् पदच्छते गच्छन्ति अमूढाः पदम् अव्ययं तत्। वाक्यांशः विश्लेषणम्। I have the columns here. अनुक्रमाङ्कः कर्तृपदीयाः कर्मपदीयाः अन्ये सुबन्ताः विधेयाः अव्ययानि कृदन्ताः तिङन्ताः। 1a निर्माणमोहाः जितसंगदोषाः अध्यात्मनित्याः विनिवृत्तकामाः सुखसुखसंज्ञैः द्वन्द्वैः विमुक्ताः अमूढाः तत् अव्ययं पदं गच्छन्ति। The phrase 1b सुखदुःखसंज्ञैः द्वन्द्वैः विमुक्ताः is also adjectival, subjectival of the verb gachanti in 1c. अन्वयशः शब्दाभ्यासः। निर्माणमोहाः जितसंगदोषाः अध्यात्मनित्याः विनिवृत्तकामाः। निर्माणमोहाः निर्माणमोह विशेषणम्। अत्र पुल्लिङ्गं प्रथमा बहुवचनं। निर्गतः मानः च मोहः च यस्मात् सः निर्माणमोहः बहुव्रीहि। मानः मान प्राइड पुल्लिंगम प्रथमा एकवचनम। मोहः मोह डेल्यूजन पुल्लिंगम प्रथमा एकवचनम। जितसंगदोषाः जितसंगदोष विशेषणम्। अत्र पुल्लिंगम प्रथमा बहुवचनम। जिताः संगस्य संगोद्भवाः वा दोषाः येन सह जितसंगदोषः। जितः जिताः जि धातोः उक्तविशेषणं जित 1 ओवर। अत्र पुल्लिंगम प्रथमा बहुवचनम्। संगस्य संगोद्भवाः संगः अटैचमेंट संगोद्भवः अराइजिंग फ्रॉम और कॉज्ड बाय संगः अटैचमेंट। दोषः फॉल्स। अध्यात्मनित्याः अध्यात्मनित्य विशेषणम्। अत्र पुल्लिंगम प्रथमा बहुवचनम्। अध्यात्मं नित्यं यस्य सः अध्यात्मनित्यः। अध्यात्मं स्पिरिचुअलिटी नपुंसकलिंगम प्रथमा एकवचनम्। नित्यं नित्य एवर प्रेजेंट विशेषणम्। अत्र नपुंसकलिंगम प्रथमा एकवचनम्। विनिवृत्तकामाः विनिवृत्तकाम विशेषणम्। अत्र पुल्लिंगम प्रथमा बहुवचनम्। विनिवृत्ताः कामाः यस्मात् सः विनिवृत्तकामः बहुव्रीहि। विनिवृत्ताः विनिवृत्त धातोः उक्तविशेषणं विनिवृत्त रिटायर्ड गॉन अवे। कामाः काम डिजायर पुल्लिंगम प्रथमा बहुवचनम्। सुखदुःखसंज्ञैः द्वन्द्वैः विमुक्ताः सुखदुःखसंज्ञैः सुखदुःखसंज्ञ विशेषणम्। अत्र नपुंसकलिंगं तृतीया बहुवचनम्। सुखं च दुःखं च इति सुखदुःखं समाहारद्वन्द्वः। सुखदुःखेन संज्ञायते इति सुखदुःखसंज्ञम् उपपत् तत्पुरुषः। द्वन्द्वैः डायलेमा क्वालिटी पेयर ऑफ ऑपोजिट्स नपुंसकलिंगं तृतीया बहुवचनम्। विमुक्ताः विमुच्य धातोः उक्तविशेषणं विमुक्त फ्रीड। अत्र पुल्लिंगम प्रथमा बहुवचनम्। अमूढाः तत् अव्ययं पदं गच्छन्ति। अमूढाः अमूढ विशेषणम्। अत्र पुल्लिंगम प्रथमा बहुवचनम्। न मूढाः इति अमूढाः न तत्पुरुषः। मुह धातोः उक्तविशेषणं मूढ डेल्यूडेड। मुह मुहं वैचित्ये दिवादिः चतुर्थगणीयः परस्मैपदी। अकर्मकः वेट टू लूज सेंसेस टू फेंट
to be foolish, to err, and hence mood deluded. Tat sarvanama. अत्र नपुंसकलिंगम द्वितीया एकवचनम. अव्ययम अव्यय इम्यूटेबल विशेषणम. अत्र नपुंसकलिंगम द्वितीया एकवचनम. पदम पद स्टेटस नपुंसकलिंगम द्वितीया एकवचनम. गच्छन्ति गम धातोः लटि प्रथमपुरुषः बहुवचनम. गम गम गतौ टू गो वादिः प्रथमणीयः परस्मैपदी सकर्मकः अनिट्. अन्वयार्थः ओवरऑल में निर्माणमोहाः जितसंगदोषाः अध्यात्मनित्याः विनिवृत्तकामाः. निर्माणमोह फ्री फ्रॉम प्राइड एंड डेल्यूजन. जितसंगदोषाः victorious over the evil of attachment. Adhyatmanityah, dwelling constantly in spirituality. Vinivrittakama, desires having completely turned away. Sukha dukha samjnaihi dvandvaihi vimuktaha, freed from the pairs of opposites signified by pleasure and pain. Amudhaha, tat avyayam padam gachanti. The undeluded reach the eternal goal. Chando Vishleshana. Nirmana moha jitasanga dosha. Dvatashakshana. Nirmana moha jitasanga dosha. Ekadashakshana. Nirmana dve dve eka. Mohaji dve dve eka. Tasanga eka dve eka. दोषा द्वे द्वे मात्राः. ततज गग गणाः. इंद्रवज्र. अध्यात्मनित्या विनिवृत्तकामाः. अध्यात्मनित्या वायु विनिवृत्तकामाः. 6 एकादश अक्षराणि. अध्यात्म द्वे द्वे एका. नित्यावि द्वे द्वे एका. निवृत्त एका द्वे एका. कामाः द्वे द्वे मात्राः. अगेन तत जग गणाः. इंद्रवज्रावृत्तम्. द्वन्द्वैर्मुक्ता सुखदुःख संज्ञैः. एकादश अक्षराणि. द्वन्द्वैर्वि द्वे द्वे एका. मुक्तासु द्वे द्वे एका. खदुःख एका द्वे एका. संज्ञैः द्वे द्वे मात्राः. ततज गग गणाः. इंद्रवज्र. गच्छन्त्यमूढाः पदमव्ययं तत्. एकादश अक्षराणि. गच्छन्त्य द्वे द्वे एका. मूढाः प द्वे द्वे एका. दमव्य एका द्वे एका. यन्तत् द्वे द्वे मात्राः. ततज गग गणाः. इंद्रवज्र. अस्मिन् पंचदशाध्याये पंचमे श्लोके इंद्रवज्रात् छन्दः. स्वाध्याय notes of self study. The avyayam padam mentioned here was mentioned in the previous shloka as yasmin gataha bhuyaha na nivartanti, on attaining which they do not return again. That is, they are freed of the cycles of births and deaths. That is, they become emancipated. They attain final beatitude. All the adjectives, nirmana mohaha, being free from pride and delusion, jitasanga doshaha, victorious over the evil of attachment, adhyatmanityaha, dwelling constantly in spirituality, vinivritta kamaha, desires having completely turned away. Also, sukhadukha samjnaihi dvandvaihi vimuktaha, freed from the pairs of opposites signified by pleasure and pain, and amudhaha, being undeluded. These 6 can be taken to be the eligibility criteria for the final beatitude. This study is complete with Padacheda, Vakyamshaya Vishleshanam, Shabdabhyasaha, Chando Vishleshanam, Anvayarthaha, and notes of self-study. The text can be read and downloaded from my blog post, to which links are given in the description box. Shubhamastu.